ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य संज्ञाप्रकरणे वयं भवामः। 47 पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः तदन्तविधिम् आदाय विचारः कृतः। नाम तत्र शब्दः यः भवति तस्य स्वस्य स्वरूपस्य ग्रहणं भवति इति यद्यपि सत्यम्, एषः विषयः अस्माभिः ज्ञातः स्वं रूपं शब्दस्य शब्दसंज्ञा इत्यनेन। तत्र क्वचित् शब्दः स्वस्यापि ग्राहकः भवति, परन्तु सः शब्दः यस्य अन्ते उपविष्टः भवति तस्यापि बोधकः भवति इति अस्माभिः दृष्टं। परन्तु सः विषयः अस्माभिः विशेषणशब्दस्य कृते एव उक्तः। अतः अस्माभिः दृष्टं यत् येन विधिस्तदन्तस्य इति सूत्रं, तस्य सूत्रस्य विशेषणं तदन्तस्य संज्ञा स्यात् स्वस्य च रूपस्य इति उदाहरणमपि अस्माभिः दृष्टम् इति सूत्रार्थः अस्माभिः दृष्टः। तत्र सूत्रार्थस्य वाक्यद्वयं कृतं। तयोः द्वयोः वाक्ययोः उदाहरणद्वयमपि पृथक् पृथक् अस्माभिः दृष्टं। प्रथमं वाक्यं तत्र विशेषणं तदन्तस्य संज्ञा स्यात् इति प्रथमम् उदाहरणं दृष्टं। ततश्च तद्विशेषणं स्वस्य च रूपस्य संज्ञा अर्थात् बोधकः भवति इत्यपि अस्माभिः दृष्टम्। एवञ्च तत्र सूत्रस्य अर्थः कथं लब्धः इत्यपि विचारः अस्माभिः कृतः। नाम विशेषणम् इति अर्थः कुतः आगतः। तत्र येन इति करणे तृतीया भवति। पाणिनिः तु तत्र शास्त्रकृत् भवति, कर्ता। शास्त्रं कृतवान् इति शास्त्रकृत्, एवं किल। अतः तत्र इ रूपात् धातोः अच् प्रत्ययस्य विधानम् एरच् इत्यनेन सूत्रेण पाणिनिना क्रियते। तत्र करणं भवति व्यापारवत् इति पठितम्। अपि च व्यापारवत्वे सति तत्र एरज् इति विशेषणस्य इत्यत्र एरज् इत्यत्र यः विशेषणः वर्तते इकारः, तस्य पाणिनिकर्तृकविधानक्रियायां नाम तस्य करणरूपस्य इकारस्य इतरव्यावर्तनं तत्र व्यापारः भवति। नाम विशेषणस्य यल्लक्षणं यः धर्मः सः तस्मिन् अस्ति। अतः अयं विशेषणं तदन्तस्य संज्ञा स्यात् इति अर्थः लभ्यते। सा च युक्तिः अस्माभिः विस्तरेण गतपाठे विचारिता। तत्र यद्यपि सरलतया बोधनाय आदौ एव मया भवतां पुरतः उदाहरणानि स्थापितानि, परन्तु व्याख्याक्रमेण तु वयम् इदानीम् अग्रे तेषाम् उदाहरणानां विषये पठिष्यामः। नाम व्याख्याता कानि उदाहरणानि, तानि एव उदाहरणानि वा यानि अस्माभिः गतपाठे चर्चितानि तानि एव उपस्थापयति वा, अथवा अन्यानि कानि सन्ति, अथवा तानि एव यदि सन्ति तर्हि पुनः व्याख्यातुः क्रमानुसारं श्रवणेन अपि अस्माकं गतपाठे श्रुतः विषयः दृढतां यास्यति। अस्तु। एवञ्च अन्तिमा पङ्क्तिः अस्माभिः गतपाठे व्याख्यायाः पठिता आसीत्। विशेषणसमर्पकः शब्दः यः भवति
यः भवति इति तु मया अध्याहृत्य उच्यते। विशेषणसमर्पकः शब्दः तदन्तस्य शब्दस्य विशेषणसमर्पकशब्दस्य च बोधकः भवति, बोधकः स्यात् इति यावत्। नाम इति एतावान् सूत्रार्थः अस्माकं सविधे लभ्यते इत्यर्थः। समीचीनम्। इतः अग्रे अस्माभिः पठनीयं वर्तते। एवञ्च 48 पाठः अस्माकम् अधुना आरब्धः भवति अस्य संज्ञाप्रकरणस्य। समीचीनम्। अस्तु, अग्रिमां पङ्क्तिं पश्यन्तु। ततश्च एरजित्यत्र इकारान्ताद्धातोः अच् प्रत्ययः स्यात् इकाररूपाद्धातोश्च इति फलति। नाम एरच् इत्यस्य सूत्रस्य एवं रीत्या अर्थः अस्माकं सविधे लभ्यते। समीचीनं। यद्यपि अग्रे भवन्तः यदा पठिष्यन्ति एरच् इति सूत्रं कृदन्तेषु यत्र आगमिष्यति अथवा कृत्प्रकरणे यत्र आगमिष्यति तत्र कदाचित् भवन्तः सूत्रार्थम् एवमेव पश्यन्ति। कथम्? इकारान्ताद्धातोः अच् स्यात् इति। तत्र इदं न लिखितं भविष्यति। किम्? इकाररूपाद्धातोः च इति फलति इति तत्र न स्यात् कदाचित्। तर्हि तत्र इकाररूपाद्धातोः च इति यदि न स्यात् तर्हि भवद्भिः तत्र तदन्तविधिं स्मृत्वा तत्र स्वयमेव इदम् अवगमनं कर्तव्यं भविष्यति यत् अत्र विशेषणं तदन्तस्यापि बोधकः वर्तते, स्वस्यापि बोधकः वर्तते। अर्थात् एरच् इत्यत्र एषः इ इति यस्य धातोः अन्ते तिष्ठति तस्मात् धातोः अपि अच् इति प्रत्ययं विधत्ते, अथवा एरच् इत्यनेन तस्मात् धातोः अपि अच् प्रत्ययस्य विधानं भवति। अपि च स्वयं यत्र इ इति रूपः एव धातुः भवति तस्मादपि तत्र अच् इति प्रत्ययः भवति इति एतादृशः अर्थः सर्वत्रापि अग्रे प्रायशः तत्र अस्माभिः चिन्तनीयः। नाम द्विविधः अर्थः सर्वत्रापि अग्रे तत्र सर्वत्रापि अस्माभिः चिन्तनीयः यत्र तदन्तविधेः उपस्थितिः भवति। तदन्तविधेश्च उपस्थितिः विशेष्यविशेषणयोः लब्धयोः एव सम्भवति, नान्यथा। अपवादास्तु अग्रेपि आगमिष्यन्ति। अधुनापि अस्माभिः अस्य प्रतिषेधविषये अचिरेण एव अग्रे पठिष्यते। समीचीनम्। अतः एरच् इत्यस्य एवं रीत्या सूत्रार्थः फलति इत्यर्थः। अग्रिमां पङ्क्तिं पश्यामः किं कथयति। यथा चयः अयः इति उदाहरणं ददाति। स्पष्टम् अस्ति, वयं जानीमः। चयः इति सूत्रे उक्तस्य प्रथमस्य वाक्यस्य उदाहरणं भवति। अयः इति सूत्रे उक्तस्य द्वितीयस्य भागस्य अथवा द्वितीयस्य वाक्यस्य अवान्तरवाक्यस्य उदाहरणं भवति। समीचीनं। तर्हि तत्र विशेषणं तदन्तस्य संज्ञा स्यात् इत्यस्य उदाहरणं चयः इति उक्तवान्। तदस्माभिः साधितं, क्लेशः नास्ति। चि इति अस्ति सूत्र, तत्र धातुः, तस्मात् धातोः अच् इति प्रत्ययः एरच् इत्यनेन। एरच् इत्यनेन चि इत्यस्मात् धातोः अच् प्रत्ययः अतः एव अच् प्रत्ययस्य सम्भवः अतः एव सञ्जातः, यतोहि तदन्तविधिः तत्र कारणीभूतः भवति। तदन्तविधिना उक्तः एषः इ इति यस्य अन्ते उपविष्टः अस्ति, यस्य शब्दस्वरूपस्य तस्य बोधकः भवति। अतः तस्मादपि तत्र सुप्रत्ययं कारयति, क्षन्तव्यः अच् इति प्रत्ययं कारयति इति। अतः एव सूत्रार्थः तत्र इकारान्तात् धातोः अच् स्यात् इति लभ्यते। समीचीनम्। स्वस्य च रूपस्य ग्राहकः भवति इति यदुक्तं तस्य उदाहरणं
अयः। अयः इत्यत्र इणगतौ इति धातुः। अत्र इ इति कस्यापि अन्ते न दृश्यमानः वर्तते। इण् इति धातोः यः इ इति अवशिष्टः सः न कस्यापि अन्ते दृश्यमानः वर्तते। सः कस्यापि अन्ते न दृश्यमानः वर्तते इति कृत्वा तस्य स्वस्य एव रूपस्य ग्रहणं भवति। अर्थात् इ रूपात् धातोः अपि एरच् इत्यनेन सूत्रेण तत्र अच् प्रत्ययः सम्भवति, तत्र नास्ति क्लेशः। कुतः? येन विधिस्तदन्तस्य इति नियमकारणात्। समीचीनम्। अग्रे किं कथयन्नस्ति तत् पश्यामः। अग्रे कथयति केचित्तु इत्यतः पश्यन्तु पङ्क्तिं। करणं कर्तृपरतन्त्रं, नाम करणं यद् भवति तत् कर्तुः पारतन्त्र्ये भवति, नाम कर्तुः परतन्त्रतया तिष्ठति इति। केचित्तु करणं कर्तृपरतन्त्रम् इति तृतीयया पारतन्त्र्यं लक्ष्यते। करणं किं? येन इति करणे तृतीया वर्तते खलु, येन विशेषणं बोध्यमानं वर्तते अस्माकं कृते। अतः किं कथयति? करणं कर्तृपरतन्त्रं, कर्ता कः वर्तते? सूत्रकारः पाणिनिः। करणं कर्तृपरतन्त्रम् इति तृतीयया, येन इति या तृतीया वर्तते सा तृतीया पारतन्त्र्यं लक्ष्यते, नाम पारतन्त्र्यस्य तत्र भानं जायते इति। तच्च शब्दानां विशेषणत्वेन इति विशेषणपरत्वं यच्छब्दस्य लभ्यते इत्याहुः। यत् पारतन्त्र्यं यद् वर्तते तत् शब्दानां विशेषणत्वेन भवति इति। नाम विशेषणं कदा तिष्ठति? यदा कश्चन शब्दः भवति, नाम विशेष्यशब्दः भवति। सति विशेष्ये सत्येव तत्र विशेषणस्य उपस्थितिः भवति, एवं खलु। विशेष्याभावे विशेषणम् उपस्थातुं न शक्नोति। कारणं विशेष्यमेव भवति, कार्यरूपं विशेषणम् इति वक्तुं शक्नुमः, खलु। अतः यदि विशेष्यमेव नास्ति तर्हि विशेषणमपि न भवति। परन्तु अत्र किं कथ्यते? नाम येन इत्यनेन लब्धः यः विशेषणार्थः तस्य पारतन्त्र्यम् अस्ति। कस्य पारतन्त्र्यम् अस्ति? कर्तृपारतन्त्र्यम् अस्ति। तच्च शब्दानां विशेषणत्वेन इति विशेषणपरत्वं यच्छब्दस्य लभ्यते। अतः अनेन कारणेन यच्छब्दस्य विशेषणपरत्वं लभ्यते इति युक्तिं दर्शयन्ति केचन। नाम अस्माभिः तु पूर्वं का युक्तिः दर्शिता? नाम करणे अत्र येन इति करणे तृतीया भवति, करणं च व्यापारवत् भवति। अतः तत्र पाणिकर्तृकविधानप्रक्रियायां करणस्य इतरव्यावर्तनमेव तत्र व्यापारः भवति। तच्च अत्र इतरव्यावर्तनम् अत्र करणेन क्रियमाणं वर्तते। अतः तस्य विशेषणत्वम् अस्माभिः स्वीकृतम्। एषा युक्तिः अस्माभिः पठिता। अन्ये तु विशेषणार्थस्य स्वीकाराय युक्त्यन्तरं कथयन्ति। या युक्तिः अत्र अस्यां पङ्क्तौ उक्ता वर्तते तां युक्तिं ते आश्रयन्ति। यद्यपि तया युक्त्या अपि विशेषणं येन शब्देन विशेषणार्थः एव गृह्यते इत्येव प्रतिपाद्यमानं वर्तते। अपि च अस्माभिः या युक्तिः अधुना पठिता व्याख्यायां तया युक्त्या अपि विशेषणार्थः एव अत्र प्रतिपाद्यमानः वर्तते। परन्तु नाम येन इत्यस्मात् विशेषणम् एव सिद्ध्यति इत्येव प्रतिपाद्यमानं वर्तते। परन्तु कथयति अग्रे तत्तु शब्देन्दुशेखरे दूषितं। नाम एवं रीत्या विशेषणार्थलाभः यया युक्त्या कैश्चित् आचार्यैः क्रियते तस्याः युक्त्याः तु दूषणं शब्देन्दुशेखरः इत्याख्यग्रन्थे कृतं वर्तते इत्यर्थः। समीचीनम्। आम्, इदानीं सा युक्तिः इतोपि विस्तरेण यदि ज्ञातव्या
कथञ्च तस्याः दूषणं कृतं, कथं तस्याः खण्डनं कृतं, कः समग्रोऽपि एषः विषयः, केन च सा युक्तिः उच्यते इति एतदर्थं तु उद्ग्रन्थः अस्माभिः उद्घाट्य द्रष्टव्यः। भवन्तः नागेशभट्टस्य शब्देन्दुशेखरः इत्याख्ये ग्रन्थे इतोपि अधिकजिज्ञासायै तत्र द्रष्टुं शक्नुवन्ति। सद्यः अत्र मूले एषः विषयः नास्ति, व्याख्यात्रा अपि किञ्चित् इङ्गितं दत्तं, नाम एतादृशाः अपि विचाराः सन्ति। नाम विशेषणार्थः अत्र प्रकारान्तरेण अपि लभ्यते केषाञ्चन मते, परन्तु सः विषयः तथा विशेषणार्थस्य लाभः तु शब्देन्दुशेखरे नागेशभट्टेन खण्डितः वर्तते, तस्य दूषणं कृतं वर्तते। नागेशभट्टेन दूषणं कृतं चेत् तत्र निश्चयेन किमपि प्रामाण्यं भवत्येव, यतः नागेशभट्टः नव्यव्याकरणे प्रामाणिकः। एतत् सर्वं भट्टोजिदीक्षितादीनामपेक्षया, कौण्डभट्टादीनामपेक्षया, सर्वेषामपि अपेक्षया नागेशभट्टस्य परमप्रामाण्यं नव्याः स्वीकुर्वन्ति। यद्यपि अधुनापि दीक्षितसम्प्रदायोऽपि नव्येषु अपि पुनः सम्प्रदायान्तराणि आरब्धानि वर्तन्ते। दीक्षितस्य एकः सम्प्रदायः, नाम दीक्षितशिष्याः इत्यर्थः। दीक्षितशिष्याणाम् एकः सम्प्रदायः, नागेशशिष्याणाम् एकः सम्प्रदायः। अधुनापि दीक्षितशिष्याः नागेशस्य वचनं नाङ्गीकुर्वन्ति, तत्र असन्तुष्टाः, परन्तु नागेशशिष्याः तु नागेशवचनं शृण्वन्ति। परन्तु यदा वयं स्वयं स्वाध्यायं कुर्मः तदा ज्ञायते कस्य वचनस्य प्राबल्यम् अस्ति इति। तत्तु तं स्वाध्यायं तु वयं कुर्वन्तः एव स्मः, अतः अग्रे अग्रे अस्माकं स्पष्टता निश्चयेन भविष्यति। यत् कः युक्तियुक्तं वदन्नस्ति, कः च असिद्धान्तं वदन्नस्ति। अस्तु, भवतु। तर्हि किमुच्यते, तत्तु शब्देन्दुशेखरे दूषितम्। अस्तु, तत्र दूषितं चेत् तत्रैव भवतु, वयम् अग्रे गच्छामः। अस्माभिः तावता तदन्तविधेः स्वरूपं पठितं, तदन्तविधेः विधानं पठितं। समीचीनं। तदन्तविधेः विधानं यद् अस्माभिः पठितं, नाम विशेषणं तदन्तस्य संज्ञा स्यात् स्वस्य च रूपस्य इति यद्विधानम् अस्माभिः पठितं तद् सम्यक्तया बुद्धौ स्पष्टं भवेत् एव। यतः अग्रिमः विचारः यः अस्माभिः पठनीयः वर्तते, अग्रिमः विचारः अस्ति, एकं वार्तिकमेव अस्ति। तेन वार्तिकेन तदन्तविधेः प्रतिषेधः वक्ष्यते, नाम निषेधः वक्ष्यते। नाम केषुचित् स्थलेषु तदन्तविधिः न अपेक्षितः। तदन्तविधिः सार्वत्रिकः इति नास्ति, यत्र कुत्रापि तत्र विशेषविशेषणभावः लब्धः शब्दशास्त्रे, तर्हि तत्र तेषु शब्देषु तेषां शब्दानाम् अन्वाख्यानपक्षे सर्वत्रापि तदन्तविधिः भविष्यत्येव इति यदुच्यते तत् सर्वथा नास्ति। क्वचिन् निषेधाः अपि सन्ति, ते निषेधाः अस्माभिः अग्रिमवार्तिकेन पठिष्यन्ते। आदौ प्रथमं वार्तिकं वयं पठिष्यामः, तदन्तविधेः निषेधवार्तिकम्। अतः मया पुनरपि अत्र स्मार्यते, यदि तदन्तविधिः भवताम् एतावता यानि बहु तस्मिन् विषये अतिरिक्तं चिन्तनीयम् इति नास्ति, परन्तु पुस्तके यावत् अस्माभिः पठितम्, इमानि उदाहरणानि भवन्ति। एषु उदाहरणेषु येन विधिस्तदन्तस्य इति सूत्रम् एवं रीत्या कार्यं करोति, अयं सिद्धान्तः वर्तते इति स्पष्टता यदि अस्ति, तर्हि एव तस्य तदन्तविधेः निषेधम् अपि भवन्तः ज्ञातुं शक्ष्यन्ति। यदि प्राक्तनः विषयः स्पष्टः न, तर्हि ततः अग्रिमः विषयः स्पष्टतां न याति। समीचीनम्। एवं तर्हि तत्र अग्रे उच्यते, पश्यन्तु, समासेति अर्थात् वार्तिकम् अस्ति उपरि, तत् पठनीयं। कथयति अपि व्याख्यायामेव पश्यन्तु, वार्तिकमेतत्, नाम एतद् वार्तिकम् अस्ति। उपरि पश्यन्तु, वार्तिकस्य च लक्षणं वयं जानीमः।
उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते तच्छास्त्रं वार्तिकमाहुः वार्तिकज्ञाः विचक्षणाः इति ऋलुवर्णयोः मिथः सावर्ण्यं वाच्यम् इति वार्तिकपठनसमये अस्माभिः विस्तरेण ज्ञातं भवतु। एवं तर्हि अत्र किमुच्यते चेत् समासप्रत्ययविधौ प्रतिषेधः इति वार्तिकं। तेन किमुच्यते तद् वार्तिकस्य अर्थमपि पश्यामः, पदच्छेदमादौ पश्यामः। समासश्च आदौ पदपरिचयमेव ततः अपि पूर्वं कुर्मः। समासप्रत्ययविधौ इति समासप्रत्ययविधि इति शब्दस्य सप्तमी विभक्तेः एकवचनं भवति। विधिशब्दः पुल्लिङ्गे हरिवत् रूपाणि भवन्ति इति वयं जानीमः। प्रतिषेधः, प्रतिषेधो नाम निषेधः, प्रथमान्तं पदं भवति प्रतिषेधः। प्रतिषेधः इति अकारान्तस्य शब्दस्य भवतु। समासप्रत्यय इदानीं समासप्रत्ययविधौ इति अस्ति समस्तपदम्। अस्य समस्तपदस्य इदानीं पदच्छेदः नाम विग्रहः कर्तव्यः। कथं विग्रहः? समासश्च प्रत्ययश्च समासप्रत्ययौ इति इतरेतरयोगद्वन्द्वसमासः, एवं खलु? ततः समासप्रत्यययोः विधिः समासप्रत्ययविधिः। समीचीनं? तस्मिन् समासप्रत्ययविधौ इतरेतरयोगद्वन्द्वगर्भषष्ठी तत्पुरुषसमासः वर्तते। नाम षष्ठीतत्पुरुषसमासः वस्तुतः अत्र समासप्रत्यययोः विधिः समासप्रत्ययविधिः। तस्यापि अन्तः पूर्वपदे अस्माभिः द्वन्द्वतत्पुरुषसमासः दृष्टः, तत्रापि इतरेतरयोगद्वन्द्वसमासः दृष्टः। अतः इतरेतरयोगद्वन्द्वषष्ठीतत्पुरुषसमासः वर्तते इत्यर्थः। अतः अत्र प्रतिषेधः वक्तव्यः नाम निषेधः वक्तव्यः। नाम समासविधौ प्रत्ययविधौ च तदन्तविधेः निषेधो वक्तव्यः इति अर्थः भवति वार्तिकस्य। तमेव च अर्थम् अधः व्याख्याता कथयन्नस्ति तत् पश्यन्तु। किं कथयति? समासविधौ प्रत्ययविधौ च तदन्तविधेः प्रतिषेधः अर्थात् निषेधः वाच्यः इति अर्थः भवति। तदधुना वयं क्रमशः समासविधौ तदन्तविधेः निषेधस्य उदाहरणं द्रक्ष्यामः। ततः परं प्रत्ययविधौ तदन्तविधेः निषेधस्य उदाहरणं द्रक्ष्यामः। तत्रापि परन्तु क्रमशः अस्माभिः तत्र समासविधौ तदन्तविधिः कथं प्राप्तः भवति इति आदौ तत्र अवगन्तव्यम्। आम्, तदन्तविधिः अधुना प्राप्तः वर्तते, ततः परं तस्य निषेधः अस्माभिः पठिष्यते। तदर्थं पश्यन्तु अग्रे किं कथयति। तेन कृष्णं परमश्रितः इत्यत्र द्वितीयाश्रितेति समासो न भवति इति अस्यां पङ्क्तौ समासविधौ तदन्तविधेः निषेधस्य उदाहरणं प्रदत्तं वर्तते। समीचीनम्। उदाहरणं वर्तते कृष्णं परमश्रितः इति। इदानीम् अस्याः पङ्क्तेः अवगमनाय नाम ततः अपि पूर्वं कथयामि चेत् समासविधौ तदन्तविधिः न भवति इति एतस्य विषयस्य अवगमनाय एषा पङ्क्तिः अवगन्तव्या भविष्यति। अस्याः पङ्क्तेः यदि अवगमनं कर्तव्यं तर्हि द्वितीयाश्रितातीतपतितगतात्यस्तप्राप्तापन्नैः इति द्वितीयात् तत्पुरुषसमासविधायकं यत् सूत्रं तस्य सूत्रस्य
सामान्यन अर्थः अपि च एकम् उदाहरणम् अस्माभिः भविष्यति चिन्तनीयम्। समीचीनम्। अस्तु, पङ्क्तेः अपि समन्वयनं पश्चात् भविष्यति। आदौ वयं तत्र सूत्रस्य सामान्यम् अर्थं, नाम सूत्रस्य कस्य द्वितीयाशितातिथि इत्यादि सूत्रस्य सामान्यम् अर्थं, तस्य च एकस्य उदाहरणस्य सिद्धिं कुर्मः। उदाहरणं स्वीकुर्मः। कृष्णन् श्रितः इति। समीचीनं। कृष्णन् श्रितः इत्यत्र अस्य उदाहरणस्य अर्थः कः भवति नाम कृष्णः यः वर्तते तं कृष्णम् एषः श्रितः वर्तते। श्रितः नाम वस्तुतः यः कृष्णः तस्मिन् कृष्णे एषः आश्रितः वर्तते, नाम अस्य आश्रयः यः वर्तते सः कृष्णः वर्तते इत्यर्थः। यद्यपि श्रिय सेवायाम् इति धातुः तत्र भवति, ततः क्तान्ते सति श्रितः इति प्रयोगः सिद्धः भवति। समीचीनं। तर्हि तत्र द्वितीयान्तं पदं किं वर्तते? कृष्णम् इति। अपरञ्च पदं वर्तते तत्तु प्रथमान्तं श्रितः इति। नाम कश्चन जनः अस्ति, सः कृष्णं श्रितः वर्तते, नाम कृष्णाश्रितः वर्तते इत्यर्थः। नाम कृष्णे आश्रितः वर्तते इत्यर्थः। समीचीनं। तर्हि अत्र द्वितीयाशितातीतपतितगतात्यस्तप्राप्तापन्नैः इत्यनेन सूत्रेण द्वितीया समासः भवति। तत्र समासस्य कश्चन क्रमः भवद्भिः एकस्य वा समस्तपदस्य राजपुरुषः इत्यस्य वा समासक्रमः बुद्धौ स्थापनीयः इति मया उक्तम् आसीत्। भवन्तः स्थापितवन्तः स्युः, अतः तं क्रमम् अत्रापि उपयुज्य कृष्णश्रितः इत्यस्य रूपसिद्धिं कथयामः। कृष्ण अं श्रितसु एषः लौकिकविग्रहः, नैव एषः अलौकिकविग्रहः। लौकिकविग्रहः तु कः? कृष्णं श्रितः इति लौकिकविग्रहः। कृष्ण अं श्रितसु इति अलौकिकविग्रहः। ततः प्रातिपदिकसंज्ञा समासः आदौ। समासः केन? द्वितीयाशितातीतपतित इत्यादिना सूत्रेण। ततः प्रातिपदिकसंज्ञा सुब्लुक्। सुब्लुकि सति कृष्णश्रितः, कृष्णश्रित इति लभ्यते। अनयोः समासः जातः। कृष्णश्रित इति इदानीम् एकः एव शब्दः सिद्धः। अस्मात् शब्दात् सुप्रत्ययः भवति, कृष्णश्रितः इति रूपं सिद्धं भवति। अत्र अस्माभिः अवधानं यत्र कर्तव्यं वर्तते सः अंशः वर्तते समासविधायकं सूत्रम्। तस्य अर्थं पश्यन्तु। द्वितीयाशितातीतपतितगतात्यस्तप्राप्तापन्नैः किं कथयति? द्वितीया इत्यस्य तत्र अर्थः वर्तते द्वितीयान्तं यत्पदं, द्वितीयान्तं सुबन्तं, नाम द्वितीया विभक्तिः यस्य अन्ते भवति तत्पदं। समीचीनं। शितातीत, शित अतीत पतित गत अत्यस्त प्राप्त आपन्न एतैः शब्दैः सह समस्यते क्रमशः। यथा कृष्णं श्रितः कृष्णश्रितः, द्वितीयः शब्दः कः अस्ति तत्र? अतीतः। ग्रामम् अतीतः ग्रामातीतः। एवमेव अन्येषामपि शब्दानां, ये शब्दाः अत्र पठिताः तेषामपि शब्दानाम् अत्र द्वितीयान्तेन सह समासः भवति, अथवा द्वितीयान्तं यद् वर्तते तस्य द्वितीयान्तस्य एतैः श्रितादिभिः सह समासः भवति इति अर्थः। तत्र द्वितीयान्तस्य श्रितादिभिः समासाय तत्र परिगणिताः एव शब्दाः वर्तन्ते। के ते? शितातीतपतितगतात्यस्तप्राप्तापन्नैः, एते प्राप्तापन्नाः, एते शब्दाः ते सन्ति। यैः शब्दैः सह द्वितीयान्तस्य कस्यचित् समासः भवति। एवं खलु? अतः तत्र कृष्णं श्रितः
अनयोः मध्ये समासः भवति। कृष्णश्रितः इति रूपम् अस्माभिः पूर्वं साधितम् एव। अत्र श्रितशब्दः श्रितादिषु पठितः इति कृत्वा समासः भवति। समीचीनम्। इदानीम् अत्र श्रित् नाम द्वितीयान्तस्य श्रितादिभिः सह समासः इत्युक्तं। श्रित् इत्यनेन सह समासः तु भवति सत्यं, परन्तु तत्र तदन्तविधिः प्राप्तः भवति श्रितशब्दस्य विषये। विशेषणं तदन्तस्य संज्ञा स्यात् स्वस्य च रूपस्य इति खलु उच्यते। तर्हि श्रित् इति यथा एरच् इत्यत्र इकारः कस्य विशेषणम् आसीत् इति चेत् धातोः विशेषणम् आसीत्। अतः चि इति समग्रस्यापि ग्रहणं भवति स्म। चि इत्यस्मात् समग्रात् धातोः अच् इति प्रत्ययः भवति स्म। तद्वद् अत्रापि श्रित इति यः शब्दः सः शब्दः कस्यचित् विशेषणं भवितुम् अर्हति अस्ति एव, परन्तु कस्याम् अवस्थायां विशेषणं भवति तद् ज्ञातव्यम् अस्ति। भेदः एषः। चि जि इत्यत्र केवलः नाम एरच् इत्यादिषु चि जि इत्यत्र प्रवर्तनाय केवलः विशेषणशब्दः एकः एव लभ्यते स्म, विशेषणवर्णः एकः एव लभ्यते स्म, इ इति। अत्र तु श्रित् इति एतादृशः समग्रः एव शब्दः विशेषणत्वेन उच्यमानः वर्तते। अस्तु, तर्हि तत्र तु विशेषणम् आसीत् इ, विशेष्यम् आसीत् धातुः, विशेष्यपदं। प्रकृते विशेषणं यदि श्रित् इति अस्ति तर्हि विशेष्यपदं किं स्यात् इति बुद्धौ जिज्ञासा भवताम् एतावता जाता स्यात्। एवं खलु? तर्हि उच्यते श्रित् इति यस्य शब्दस्य अन्ते भवति तस्य शब्दस्य विशेषणं भवति। कस्य शब्दस्य अन्ते श्रित् इति भवितुम् अर्हति इति चेत् एकः शब्दः उपयुज्यते, परमश्रितः इति। परमश्चासौ श्रितश्च परमश्रितः। यथा तत्र विशेषणम् इ, सः कस्य अन्ते भवति? धातोः अन्ते। अत्र विशेषणम् अस्माभिः विशेषणत्वेन अस्माभिः कः स्वीकृतः? केवलः श्रित् इति शब्दः एव अत्र विशेषणत्वेन स्वीकृतः। तत्र यदि वयम् एकं पदं स्वीकुर्मः, यथा परमश्चासौ श्रितश्च, कर्मधारय समासं तत्र कुर्मः, एकं पदं निर्मामः, समस्तपदं परमश्रितः इति। तर्हि परमश्रितः इति तादृशः शब्दः वर्तते यस्य शब्दस्य अन्ते श्रित् इति शब्दः वर्तते। यद्यपि अस्य अन्ते अकारः अस्ति, परमश्रिता तकारोत्तरवर्ती अकारः अ इति अस्ति, परन्तु वयम् अत्र श्रित् इति समग्रम् अपि समुदायं यश्च श्रित् इति वर्णसमुदायः शब्दत्वेन द्वितीया शितातीत इत्यादि सूत्रे पठितः, तं समग्रम् अपि शब्दसमुदायं शकारादारभ्य तकारोत्तरवर्ती अकारं यावत् अत्र विशेषणत्वेन स्वीकुर्वन्तः स्मः। एवं खलु? अतः अत्र विशेष्यत्वेन कः स्वीकर्तव्यः? कश्चन शब्दः स्वीकर्तव्यः। यथा तत्र धातुः, तत्र तु अधिकारवशात् धातुः इति लभ्यते स्म। अत्र अस्माभिः शब्दत्वेन कश्चन शब्दः तत्र विशेषणरूपेण चिन्तनीयः अथवा अध्याहर्तव्यः। तस्य विशेष्यरूपस्य शब्दस्य नाम परमश्रितः इत्याख्यस्य विशेष्यरूपस्य शब्दस्य अन्ते भवति श्रित इति शब्दः। अतः अत्र विशेषणम् अपि लब्धं, विशेष्यपदम् अपि लब्धं। विशेष्यस्यापि अत्र प्राप्तिः जाता, विशेषणस्यापि अत्र प्राप्तिः जाता।
तर्हि विशेष्य विशेषणभावे लब्धे येन विधिस्तदन्तस्य इत्यस्य सूत्रस्य अत्र प्रवृत्तिः भवति। किं तेन उच्यते? विशेषणं तदन्तस्य संज्ञा स्यात् स्वस्य च रूपस्य, नाम श्रित इति शब्दः यस्य अन्ते अस्ति, कस्य अन्ते वर्तते? परमश्रितः इत्यस्य अन्ते वर्तते, तस्यापि बोधकः भविष्यति, अपि च स्वस्यापि रूपस्य बोधकः भविष्यति अथवा ग्राहकः भविष्यति इति अर्थः अत्रापि लब्धः भविष्यति। साक्षात् तथैव यथा अस्माभिः तत्र दृष्टम्, इकारान्तात् धातोः अच् प्रत्ययः भवति। इकारः ईरूपः यः धातुः तस्मात् अपि अच् इति प्रत्ययः भवति इत्यादौ यथा दृष्टं तद्वद् एव अत्रापि स्यात्। तथा चेत् द्वितीयाश्रितातीत् इत्यादि सूत्रस्य द्विविधः अर्थः स्यात्। एकः अर्थः तु द्वितीयान्तं यत् प्रातिपदिकं तस्य श्रितान्तादिभिः सह समासः स्यात् इत्यपि अर्थः स्यात्। अपि च द्वितीयान्तं यत् प्रातिपदिकं तस्य श्रितादिभिः सह समासः स्यात्। श्रितादयः के? श्रितातीत पतित गतात्यस्थ प्राप्तापन्नाः, एते श्रितादयः वर्तन्ते। अतः अत्र उदाहरणाय एकः श्रितशब्दः स्वीकृतः, अन्यत्रापि सर्वत्र तथैव अवगन्तव्यम्। समीचीनम्। एवं तर्हि अत्र वस्तुतः सूत्रार्थः कथं वर्तते? द्वितीयान्तं श्रितादिभिः सह, श्रितादिप्रकृतिकैः सह समस्यते, श्रितादिप्रकृतिकैः सुबन्तैः सह समस्यते इति वस्तुतः सूत्रार्थः। कस्य? द्वितीयाश्रितातीत इत्यादि सूत्रस्य। परन्तु तदन्तविधिः यदि अत्र स्वीकृतः तर्हि सूत्रार्थः कथं भविष्यति? द्वितीयान्तं यत् प्रातिपदिकं तद् श्रितान्तादिभिः सह समस्यते इत्यपि सूत्रार्थः पक्षे लब्धः भविष्यति। आम्, द्वितीयान्तम् इत्यत्र तु तदन्तविधिः अस्ति एव। तत्र सूत्रं किमस्ति? द्वितीयाश्रितातीत्। तत्र द्वितीया इत्यनेन कः अर्थः स्वीक्रियते? द्वितीयान्तं। तत्र तु तदन्तविधिः अस्ति एव। अतः द्वितीयान्तम् इति समासः अस्ति खलु, नाम समाससूत्रं वर्तते खलु। अतः द्वितीयान्तम् इति इत्यत्र तदन्तविधिद्वारा द्वितीया इत्यस्य द्वितीयान्तम् इति अर्थः कुतः कृतः? तथा यदि शङ्का, तर्हि सा शङ्का न भवेत् बुद्धौ। कुतः? यतः द्वितीया इति कथनसमये तु सहनसमासस्य विषयः। द्वितीया इत्यनेन तु द्वितीयाविभक्तौ विद्यमानः कश्चन प्रत्ययः गृह्यते, एवं खलु। अतः प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति अग्रे नियमः पठिष्यते। अतः द्वितीया, केवलद्वितीया इति उच्चार्यते सति तु समासविधिः तत्र न गम्यमानः वर्तते। अतः द्वितीयान्तम् इति तु भविष्यति। विचारः वर्तते यैः सह समासः कर्तव्यः वर्तते समासविधौ अत्र, तेषां सन्दर्भे अपि तदन्तविधिः स्वीकर्तव्यः वा अथवा न इति अस्ति विचारः। तर्हि किं कुर्मः? तदन्तविधिः प्राप्तः अस्ति। क्व प्राप्तः अस्ति इति चेत् अत्रैव खलु अस्माकं श्रितान्तादिभिः स्यात् समासः इति सूत्रार्थः लभ्यमानः वर्तते। तदन्तविधिः यदि स्यात्, तदन्तविधेः अभावे तु क्लेशः एव नास्ति। द्वितीयान्तं श्रितादिभिः सह समस्यते, समाप्तम्। अतः एव वयं कृष्णं श्रितः, तत्र द्वितीयान्तं वर्तते कृष्णम् इति। श्रितशब्दः वर्तते, तेन सह समासः भवति, कृष्णश्रितः इति रूपं निर्मामः। परन्तु यदि द्वितीयान्तं श्रितान्तादिभिः समस्यते इति अर्थः तदन्तविधिद्वारा स्यात्, तदन्तविधिद्वारा अयम् अर्थः यदि लब्धः भवेत्, तर्हि तु तत्र कृष्णं परमश्रितः, परमश्रितः यस्य अन्ते श्रितशब्दः वर्तते,
तदन्तेन श्रितान्तेन शब्देन परमश्रित इत्यनेन सह अपि समासः भविष्यति। तर्हि कृष्णं परमश्रितः इत्यत्र अपि समासः भवेत्, यस्तु नेष्टः। तर्हि रूपं किं भविष्यति? कृष्णपरमश्रितः इति प्रयोगः भविष्यति। कृष्णपरमश्रितः इति प्रयोगः नापेक्षितः, अनिष्टः प्रयोगः। कदापि अत्र समासः न भवति। कृष्णं परमश्रितः इत्येव तत्र असमासत्वेनैव प्रयोगः कर्तुं शक्यते। कुतः? अस्माकं वाङ्मये तथा प्रयोगः न व्यवह्रियते। अतः कृष्णं परमश्रितः इत्येव वक्तव्यं। कृष्णपरमश्रितः इति समस्तपदं न भवति, समासो न भवति। परन्तु समासः प्राप्यमाणः वर्तते। कथं प्राप्यमाणः वर्तते? तदन्तविधिबलात् प्राप्यमाणः वर्तते समासः। सः समासः मा भूत् इति एतदर्थमेव अत्र समासविधौ तदन्तविधेः प्रतिषेधः उच्यते। केन? समासप्रत्ययविधौ प्रतिषेधः इत्यनेन वार्तिकेन। कस्य प्रतिषेधः? तदन्तविधेः प्रतिषेधः। तत्रापि वयं समासविधौ तदन्तविधेः प्रतिषेधस्य उदाहरणं पश्यन्तः स्मः। समासविधौ प्रत्ययविधौ तदन्तविधेः उदाहरणं तु पश्चात् द्रष्टव्यम् अस्ति। सद्यः अस्माकं चिन्तनं क्व प्रवर्तते? समासविधौ तदन्तविधेः निषेधः, नाम समासविधौ तदन्तविधिः न भवति इत्यस्य निषेधः सद्यः प्रचलन् वर्तते इति। समीचीनम्। एवं तर्हि समासविधिः कः भवति इति चेत् प्रकृतसमासविधिः अस्ति द्वितीयाशितातीतपतितगतात्यस्तप्राप्तापन्नैः इति। समीचीनम्। तर्हि अस्मिन् समासविधौ तदन्तविधिः यः प्राप्यमाणः अस्ति, यथा यथा प्राप्यमाणः अस्ति तच्च अस्माभिः विचारितमेव, तस्य निषेधः भवति। तस्य निषेधः भवति अतः द्वितीयाशितातीति इत्यस्य सूत्रस्य अर्थः द्वितीयान्तं शितादिभिः सह समस्यते इति एतावान् एव अर्थः भवति, न तु द्वितीयान्तं शितान्तादिभिः सह समस्यते इति अर्थः न भवति। समीचीनम्। अयं विषयः बुद्धौ स्थापनीयः। अतः एव समासविधौ तदन्तविधेः निषेधः क्रियते। इदानीं भवत्सु यैः नाम यदि भवद्भिः तदन्तविधिः सम्यक्तया पठितः तदा एव अत्र तदन्तविधेः कथं प्राप्तिः वर्तते इत्यपि विषयः अवगतः भवति। कुत्र? कृष्णं परमश्रितः इत्यादिषु, नाम द्वितीयाशीतपतितगतात्यस्ति इत्यादिषु च प्राप्तस्य च समासप्रत्ययविधौ प्रतिषेधः इत्यनेन निषेधे सति तदन्तविधेः बाधः भवति। अतः द्वितीयान्तं शितादिभिः प्रकृतिकैः समस्यते इत्येव अर्थः भवति, न तु द्वितीयान्तं शितान्तादिभिः प्रकृतिकैः सह समस्यते इति अर्थः। द्वितीयान्तं शितान्तादिभिः प्रकृतिकैः सह समस्यते इति अपि यदि अर्थः अभीप्सितः स्यात् तर्हि तत्र निश्चयेन कृष्णपरमश्रितः इत्यादीनि अनिष्टानि रूपाणि भविष्यन्ति, परन्तु रूपाणि तु कृष्णं परमश्रितः इत्यादीनि एव उदाहरणानि तत्र अस्माकम् अपेक्षितानि सन्ति। अतः समासविधौ अपि तदन्तविधेः सङ्क्रमणं न भवेत् इति कृत्वा तस्य सङ्क्रमणस्य कृते अत्र समासप्रत्ययविधौ प्रतिषेधः इति तत्र वार्तिकाख्यं वेक्सीन् निर्मीयते, औषधं निर्मीयते। यथा अद्यत्वे कोरोना सङ्क्रमणम् अस्ति अतः, परन्तु तस्य वेक्सीन् तु न लभ्यमानं वर्तते, परन्तु अस्माकं शास्त्रे सर्वस्यापि वेक्सीन् अस्ति। तत्र विनोदाय कथयामि, अन्यथा मा चिन्तयन्तु। अत्र पाणिनिः स्वयमेव आदौ तत्र व्यवस्थां करोति, परन्तु व्यवस्थां कुर्वतः तस्य सकाशे केचन वैरस् रूपेण परिवर्तिताः भवन्ति। केचन नियमाः ते अनियमाः जायमानाः भवन्ति।
परन्तु तेषां नियन्त्रणाय पाणिनिना सम्यक्तया तत्र तत्र वचनम् उक्त्वा व्याक्सीन् निर्मितं भवति। क्वचित् यस्य व्याक्सीन् पाणिनिना न निर्मितम् अस्ति तस्य व्याक्सीन् वार्तिककारः निर्माति। यथा वार्तिककारः वैज्ञानिकः अस्ति, अपरः वैज्ञानिकः अस्ति अस्माकं। यतः तदन्तविधिः तु कृतः, परन्तु निषेधः वक्तव्यः खलु, अन्यथा कोरोना दैत्यः नाम तदन्तविधिः एव क्वचित् कोरोना कार्यं करिष्यति। समासविधौ अपि कृष्णं परमश्रितः इत्यत्रापि अनिष्टं करिष्यति, तत्तु नापेक्षितम्। एवं खलु। एवमेव तत्र प्रत्ययविधौ अपि तद्वदेव अवगन्तव्यम्। अतः वार्तिककारः अस्माकं वैज्ञानिकः तत्र समासप्रत्ययविधौ प्रतिषेधः इति व्याक्सीन् निर्माति। यः नियमः कोरोनात्वेन आत्मानं परिवर्तयितुं चिन्तयन् आसीत् तं मर्यादायां स्थापयति। अस्तु, यदा उभाभ्यामपि कृताभ्यां नियमाभ्याम् अपि कश्चन अनियमः प्रसक्तः भवति अथवा अव्यवस्था इव जायमाना भवति कोरोनारूपेण, तदा तस्य कृते व्याक्सीन् निर्मातुम् अस्माकं सविधे तृतीयः महर्षिः भवति पतञ्जलिः। सः तु सर्वस्यापि उपचारं करोति। सः तस्य पुरतः यत्किमपि कोरोना न प्रचलति नाम यः कोऽपि अनियमः न प्रचलति, सः सर्वस्यापि वैद्यः अस्ति, परमवैद्यः। अतः एव योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोतं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। अतः सः तु शब्दज्ञोऽपि वैद्योऽपि एवं खलु, चिकित्सकोऽपि, अपि च योगी अपि इत्यर्थः। अतः तस्य पुरतः तु कस्यापि यः कोऽपि कोरोना न प्रचलति, सः तु सर्वस्यापि उपायं करोति इति विनोदाय उक्तम्। एवञ्च एतावता अस्माभिः समासविधौ तत्र तदन्तविधेः प्रतिषेधस्य इदम् एकम् उदाहरणं दृष्टं भवति। इदानीं वार्तिके द्वितीयः अपि विषयः वर्तते, नाम निषेधवार्तिके। निषेधवार्तिके द्वितीयः विषयः कः वर्तते, नाम प्रत्ययविधौ तदन्तविधेः निषेधः। प्रत्ययविधावपि तदन्तविधेः निषेधो भवति इति। एवं किल, तस्य उदाहरणम् अग्रे द्रष्टव्यं वर्तते। तदर्थं व्याख्यायाः पङ्क्तिः अस्तु, प्रत्ययविधौ प्रतिषेधं पठिष्यामः, परन्तु ततः पूर्वं व्याख्यायाः या पङ्क्तिः तां पुनः पश्यन्तु। अवगता मानवा इति आत्मचिन्तनं कुर्वन्तु, पश्यन्तु। तेन किं समासविधौ तदन्तविधेः निषेधेन कृष्णं परमश्रितः इत्यत्र द्वितीयाशितेति समासो न भवति। द्वितीयाशितात् तीतपतित इत्यादिना सूत्रेण समासः न भवति। कुतः? यतः सूत्रस्य अर्थः एव अयं भवति यत् द्वितीयान्तं शितादिभिः सह समस्यते, न तु द्वितीयान्तं शितान्तादिभिः सह समस्यते। शितादिभिः समस्यते, श्रितान्तादिभिः समस्यते, पृथक् विषयद्वयम् अस्ति। अत्रैव अवधानं कर्तव्यम्। अपि च तदन्तविधेः प्राप्तिः सम्यक् अत्र अवगन्तव्या, ततः परं तस्याः निषेधः वार्तिकद्वारा कर्तव्यः इति। उत्तमं, समीचीनम्। इदानीं वयं तत्र पठिष्यामः यत् प्रत्ययविधौ तदन्तविधिः किमर्थं नापेक्षिता। प्रत्ययविधौ अपि तदन्तविधेः निषेधः इदानीम् अस्माभिः प्रतिपाद्यमानः वर्तते। तदर्थं तत्र अग्रिमा पङ्क्तिः पठनीया। कथयति, व्याख्यातारं पश्यन्तु। सूत्रनडस्य गोत्रापत्यं सौत्रनाडिः इति अत इञ अनुशतिकादीनां च अत इञ अनुशतिकादीनां च इति उभयपदवृद्धिः। अत्र नडादिभ्यः फक् इति न भवति। समीचीनम्। अस्तु, वदामि। इति पङ्क्तिः अस्माभिः नाम आसु तिसृषु पङ्क्तिषु
कासु इतः आरभ्य कुतः सूत्रनडस्य गोत्रापत्यं सौत्रनाडिः इति एका पङ्क्तिः अत अनुशतिकादीनां च इति उभयपदवृद्धिः इति द्वितीया पङ्क्तिः अत्र नडादिभ्यः फक् इति न भवति इति च तृतीया पङ्क्तिः या अस्ति तस्याः नाम इति एतत् पङ्क्तित्रयस्य अर्थं विज्ञाय अस्माभिः कथं प्रत्ययविधौ तदन्तविधिः प्राप्तः भवति इति विषयः आदौ अवगतः भविष्यति। ततः परं प्रत्ययविधौ तदन्तविधेः प्रतिषेधेन च किम् इष्टं साधितं भवति सः अपि विषयः अस्माकं स्फुटः भविष्यति। समीचीनं। तर्हि तत्र कथयति सूत्रनडस्य गोत्रापत्यं सौत्रनाडिः कश्चन वर्तते, तस्य नाम वर्तते सूत्रनडः। किं नाम वर्तते? सूत्रनडः। तस्य गोत्रापत्यम्, अपत्यम् इत्यस्य तु अर्थं भवन्तः जानन्ति, सन्ततिः। इदं गोत्रापत्यं किमस्ति भोः इति वयं तत्र तद्धितप्रकरणेषु ज्ञास्यामः। अपत्यं पौत्रप्रभृतिगोत्रम् इति गोत्रसंज्ञाविधायकं सूत्रं यदा वयं तद्धितेषु पठिष्यामः तदा स्फुटं भविष्यति। भवतां यदि प्राज्ञानं किञ्चित् तद्धितानां वर्तते तर्हि भवताम् ईषद्वा तत्र परिचयः स्यात्, न स्यात् यदि तर्हि तद्धितेषु भविष्यति। सद्यः गोत्रापत्यम् इत्यत्र गोत्र इति शब्दस्य कः अर्थः इति पूर्णतया अवगन्तव्यमिति नास्ति। कुतः? यतः अस्माकं विचारः कश्चन अत्र भिन्नः जायमानः अस्ति। वयम् अत्र तदन्तविधेः प्रतिषेधं स्मः पठन्तः। भवतु। एवञ्च तत्र कश्चन सूत्रनडः तस्य गोत्रापत्यम् इत्यस्मिन् अर्थे प्रयोगः व्यवह्रियते सौत्रनाडिः इति। यथा दशरथस्य अपत्यं पुमान् दाशरथिः कः? श्रीरामः। एवमेव सूत्रनडस्य गोत्रापत्यं पुमान् अथवा गोत्रापत्यं नाम तस्य सन्ततिः यः अस्ति सः सौत्रनाडिः इति भवति। कथं तद्भवति? तद् अग्रे कथयन् अस्ति। पश्यन्तु अग्रे किम् उक्तवान्? अत भवन्तः यदि बुद्धौ स्थापयितुं शक्नुवन्ति बुद्धौ स्थापयन्तु, अन्यथा पुस्तके प्रक्रिया लेखनीया। यदा प्रक्रियायाः विचारः भवति तदा, यदा प्रक्रिया पुरतः भवति यदि तदा तत्र सिद्धान्तस्यपि बुद्धिः प्रसरति। पुरतः नाम पुस्तिकायां भवेत् अथवा भवतां बुद्धौ भवेत्, तावदेव। अस्तु। तर्हि सूत्रनडस्य गोत्रापत्यम् इत्यस्मिन् अर्थे सूत्रनड इत्यस्मात् शब्दात् अत इञ इत्यनेन सूत्रेण इञ इति प्रत्ययः क्रियते। कः प्रत्ययः? इञ इति। इञः इ इति अवशिष्यते। का स्थितिः जायते? सूत्रनड इ इति ञित् अस्ति खलु, अतः तद्धितेष्वचामादेः इत्यनेन सूत्रेण सूत्रनड इत्यत्र तद्धितेष्वचामादेः इति अपि प्रबाध्यत्र अन्यत् सूत्रं प्रवर्तते। तद् अस्ति नाम तद्धितेष्वचामादेः इत्यस्य नियामकं नाम तस्मिन् एव क्रमे किञ्चन नियामकं सूत्रम् इतोपि वर्तते। अनुशतिकादीनाञ्च इति अग्रेव कथयन् अस्ति। पङ्क्तौ पश्यन्तु। अनुशतिकादीनाञ्च इति उभयपदवृद्धिः नाम तद्धितेषु चामादेः अनुशतिकादीनाञ्च अनयोः कार्यं समानमेव, परन्तु तद्धितेषु चामादेः इत्यनेन केवलस्य आदेः एव अचः नाम प्रथमस्य एव अचः वृद्धिः क्रियते। एवं खलु? अनुशतिकादीनाञ्च इत्यनेन सूत्रेण तु समासे प्रथमस्य पदस्य आद्यस्य स्वरस्यापि वृद्धिः विधीयते, अपि च द्वितीयं यत् पदं वर्तते तस्यापि
वृद्धिः विधीयते। उभयोः पदयोः आदिवृद्धिः विधीयते। अतः एषा वृद्धिः, का वृद्धिः? अनुशतिकादीनाञ्च इति एषा वृद्धिः उभयपदवृद्धिः इत्युच्यते। एवं खलु? अतः तत्र सूत्रनड इञ इत्यवस्थायाम् अनुशतिकादीनाञ्च इत्यनेन सूत्रेण सूत्र इत्यस्य नड इत्यस्य, सूत्र इत्यस्य यः अस्ति ऊ, तस्य नड इत्यस्य नकारोत्तरवर्ती अस्ति यः, उत्तरवर्ती यः वर्तते अकारः, तस्य च अनयोः द्वयोः अपि स्थाने वृद्धिवर्णविधानं क्रियते। तच्च स्थानसाम्यात्। सूत्र इत्यत्र ऊ स्थाने औ इति वृद्धिवर्णः आगच्छति। का स्थितिः जाता? सौत्र। नड इत्यत्र च नकारोत्तरवर्ती यः अकारः वर्तते तस्य स्थाने आ इति वृद्धिवर्णः भवति। अतः सौत्रनाड इ इति स्थितिः जायते। समीचीनं। सौत्रनाड इ इत्यवस्थायाम् एकं सूत्रं यस्येति च, तेन सूत्रेण सौत्रनाड इत्यत्र डकारोत्तरवर्ती यः अकारः तस्य लोपः क्रियते। समीचीनं। सौत्रनाड् इ मेलनेन किं जायते? सौत्रनाडि। विशिष्टत्वात् सुप्रत्ययः सस्यऋत्वविसर्गे सति सौत्रनाडिः इति प्रयोगः सिद्धः भवति। समीचीनम्। इति अस्माभिः नाम सूत्रनडस्य अपत्यं कः भवति? सौत्रनाडिः इति भवति इति अस्माभिः एतावता पठितं। समीचीनम्। इति तु रूपसिद्धिः ज्ञाता। सद्यः अत्र तदन्तविधेः स्पर्शः अपि न कृतः। तदन्तविधिः कथं प्राप्तः इति विचारः एतावता न कृतः वर्तते। अपि च निषेधस्तु तदन्तविधिः कथं प्राप्यमाणः वर्तते, ततः परमेव निषेधविषयः अपि अत्र चर्चयिष्यते। परन्तु तदन्तविधेः प्राप्तिम् अवगन्तुम् अपेक्षिता रूपसिद्धिः अस्माभिः सौत्रनाडिः इति कृता। सौत्रनाडिः इत्यस्य रूपसिद्धिः कृता। नाम तत्र का प्रकृतिः अपेक्षिता, कः प्रत्ययः अपेक्षितः इत्यादि सर्वं विचारितम्। अपेक्षितं तु रूपम् अस्ति सौत्रनाडिः इत्येव। समीचीनम्। अग्रे कथयति पश्यन्तु। अत्र नडादिभ्यः फक् इति फक् न भवति। एकः प्रत्ययः वर्तते, तस्य प्रत्ययस्य नाम वर्तते फक्। सः प्रत्ययः कित् वर्तते, तस्य कः अवशिष्यते? फ। केन सूत्रेण तद् विधीयते? अत्रैव खलु नडादिभ्यः फक् इति। नडादिभ्यः फक् इत्यस्य सूत्रस्य अर्थः कः? तदादौ ज्ञातव्यं। तस्य अर्थः भवति, तत्र नडादिगणः एव एकः वर्तते। नड आदौ येषां ते नडादयः, तत्र केचन शब्दाः सूत्रकारेण पठिताः वर्तन्ते। एवं किल? तर्हि नडादिगणपठितेभ्यः शब्देभ्यः अथवा नडादिभ्यः शब्देभ्यः फक् प्रत्ययः भवति इति तेन उच्यते। तस्य सूत्रस्य उदाहरणं किं? तदपि एकवारं भवद्भिः श्रोतव्यम्। नडशब्दः भवति, तस्मात् फक् प्रत्ययः भवति। केन? नडादिभ्यः फक्। कुतः? यतः नडशब्दः नडादिगणे पठितः अस्ति, अतः फक् प्रत्ययः भवति। नड् फक्, फकः फ अवशिष्यते। नड फ, नड फ इत्यवस्थायाम् एकं सूत्रम् अस्माभिः अग्रे पठिष्यते स्त्रीप्रत्ययप्रकरणे। आयने ईनीयः फडखजगां प्रत्ययादीनां। तेन सूत्रेण फ स्थाने आयन् इति आदेशः भवति। फकारोत्तरवर्ती अकारस्तु तथैव तिष्ठति। व्यञ्जनरूपस्य फ स्थाने एव आयन् इति नकारान्तः आदेशः भवति। का स्थितिः जायते? नड आयन् अ, नड आयन। समीचीनं। ततः यस्येति चैत्यनेन नड इत्यत्र विद्यमानः यः अकारः तस्य लोपः भवति।
नड् आयन नडायन इति जायते। ततः सुप्रत्ययः सस्य ऋत्वे विसर्गे सति फक् कित् अस्ति, अतः आदिवृद्धिः अपि भविष्यति, तदपि स्मरन्तु। नकारोत्तरवर्ती अकारः तस्य स्थाने आ केन तद्धितेष्व चामादेः इत्यनेन भविष्यति। अतः नाडायनः इति रूपं सिद्ध्यति। समीचीनम्। एतावत्पर्यन्तम् अस्माभिः नाडायनः इति प्रयोगः कथं सिद्ध्यति, सौत्रनाडिः इति च प्रयोगः कथं सिद्धः इति उभयत्र प्रयोगौ दृष्टौ। इदानीं तदन्तविधिः कथं प्राप्तः अत्र वर्तते, कथञ्च तस्य निषेधः भवति इति विषयः पठनीयः वर्तते। तञ्च विषयं वयम् अग्रिमे पाठे पठिष्यामः। अस्मिन् पाठे भवन्तः एतावदेव विचिन्त्य आगच्छन्तु। इतः अग्रे अस्माभिः विचारः अस्ति कर्तव्यः। नाम प्रत्ययविधौ तदन्तविधेः प्रतिषेधसम्बद्धः एव विचारः इतोपि न सम्पन्नः वर्तते। सः अग्रिमविषये विचारयिष्यते। एतावत्पर्यन्तं भवन्तः दृष्ट्वा आगच्छन्तु। अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च संज्ञाप्रकरणस्य 48 पाठः एषः समाप्तिं गतः।